स्यात् सर्वाभौम सर्वायुगान्तादपरालदादपृथिव्येशमर्वादियान्तः एकराडिद्धवसलोकभिगतां भरतापरवेष्टानां भरतस्य वासनगृहे आविचितस्ताम्बे विश्वे देवाः समासमैति हरिः ओम्। वक्रतुण्डाय धीमहि तन्नः प्रचोदयात् हरिः ओम्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् हरिः ओम्। नारायणाय च विद्महे वासुदेवाय च धीमहि तन्नो विष्णुः प्रचोदयात् हरिः ओम्। महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् हरिः ओम्। जलाधिनाथाय च विद्महे वरुणदेवाय च धीमहि तन्नो झूलेलाल प्रचोदयात्। श्रीमन्तिकालकुलचम्पकपाटलाते पुन्नागजातकरवीररसालपुष्पै जलवप्रभालतुलसीदलमञ्जरेवि तां पूजयामि जगदीश्वर मे प्रसीद। प्राणां परमेश्वर मन्त्रपुष्पाञ्जलिं समर्पयामि।